श्री श्री चंडिका परमेश्वरी देव्याः आवाहयामि स्थापयामि पूजयामि रेणुकाम्ब देव्याः आवाहयामि स्थापयामि पूजयामि उपलम्ब देव्याः आवाहयामि स्थापयामि पूजयामि। ओम कैलासे कमनीय रत्न खचिते कल्पद्रुमूले स्थितं कर्पूरस्फटिकेन्दु सुन्दरतरङ्गात्यायनी सेवितं गङ्गोत्तुङ्गतरङ्गरञ्जितजटाभारं कृपासागरं कण्ठालङ्कृतशेषभूषणमहं मृत्युञ्जयं भावये। ह्रीङ्कारासनगद्भितानलसिकां सौक्लीं कलां बिभ्रतीं सौवन्नां वरधारिणी पदसुता धूतां त्रिनेत्रोज्ज्वलां वन्दे पुस्तकपाशमङ्कुशधरां सद्भूषितामुज्ज्वलां त्वां गौरीं त्रिपुराम्बरात् परकलां श्रीचक्रसञ्चारिणीम्। अस्मिन् कलशेषु पार्वती परमेश्वरमावाहयामि, श्री शिवनागमल्लेश्वर स्वामिनमावाहयामि, स्थापयामि, पूजयामि। मंडपस्थावाहयते